श्रीमात्रे नमः। श्रीमत्कामेश्वर प्रेमभूषणं शुभपोषणं श्रीमत्रीं भाग्यसौभाग्यधात्रीं कामेश्वरीं भजे। हरिद्राकुंकुम श्रीमद्वस्त्रालंकारशोभितां जननीं जगतां देवीं शुभकामेश्वरीं भजे। उद्यद्भामतमाशोभां अरुणाम्बरभासुरां रत्नसिंहासनासेनां भाग्यकामेश्वरीं भजे। पाशांकुशधरां इक्षुषरासशरधारिणीं दौर्भाग्यनाशिनीं सौभाग्यकामेश्वरीं भजे। जगत्कुटुंबिनीं धन्यां कारुण्यान्याम् अमृतवर्षिणीं दरास्तेरासनां वित्यं दिव्यकामेश्वरीं भजे। श्रीमाता जगतां पूता पद्मनाभकविस्तुता सर्वेषामपि सर्वासां भूयोत्रोभाग्यवर्षिणी। ओम शांति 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 ही। श्रीमात्रे नमः। श्रीमत्कामेश्वर प्रेमभूषणं शुभपोषणं श्रीमत्रीं भाग्यसौभाग्यधात्रीं कामेश्वरीं भजे। हरिद्राकुंकुम श्रीमद्वस्त्रालंकारशोभितां जननीं जगतां देवीं शुभकामेश्वरीं भजे। उद्यद्भामतमाशोभां अरुणाम्बरभासुरां रत्नसिंहासनासेनां भाग्यकामेश्वरीं भजे। पाशांकुशधरां इक्षुषरासशरधारिणीं दौर्भाग्यनाशिनीं सौभाग्यकामेश्वरीं भजे। जगत्कुटुंबिनीं धन्यां कारुण्यान्याम् अमृतवर्षिणीं दरास्तेरासनां वित्यं दिव्यकामेश्वरीं भजे। श्रीमाता जगतां पूता पद्मनाभकविस्तुता सर्वेषामपि सर्वासां भूयोत्रोभाग्यवर्षिणी। ॐ शांति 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 ही। श्रीमात्रे नमः। श्रीमत्कामेश्वर प्रेमभूषणं शुभपोषणं श्रीमत्रीं भाग्यसौभाग्यधात्रीं कामेश्वरीं भजे। हरिद्राकुंकुम श्रीमद्वस्त्रालंकारशोभितां जननीं जगतां देवीं शुभकामेश्वरीं भजे। उद्यद्भामतमाशोभां अरुणाम्बरभासुरां रत्नसिंहासनासेनां भाग्यकामेश्वरीं भजे। पाशांकुशधरां इक्षुषरासशरधारिणीं दौर्भाग्यनाशिनीं सौभाग्यकामेश्वरीं भजे। जगत्कुटुंबिनीं धन्यां कारुण्यान्याम् अमृतवर्षिणीं दरास्तेरासनां वित्यं दिव्यकामेश्वरीं भजे। श्रीमाता जगतां पूता पद्मनाभकविस्तुता सर्वेषामपि सर्वासां भूयोत्रोभाग्यवर्षिणी। ॐ शांति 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 ही। श्रीमात्रे नमः। श्रीमत्कामेश्वर प्रेमभूषणं शुभपोषणं
श्रीमत्रीं भाग्य सौभाग्यधात्रीं कामेश्वरीं भजे। हरित्रा कुंकुम श्रीमद्वस्त्रालंकारशोभितां जननीं जगतां देवीं शुभकामेश्वरीं भजे। उद्यद्भामतमाशोभां अरुणाम्बरभासुरां रत्नसिंहासनासेनां भाग्यकामेश्वरीं भजे। पाशांकुशधरां इक्षुषरासशरधारिणीं दौर्भाग्यनाशिनीं सौभाग्यकामेश्वरीं भजे। जगत्कुटुंबिनीं धन्यां कारुण्यान्याम् अमृतवर्षिणीं दरास्ते रासनां वित्यं दिव्यकामेश्वरीं भजे। श्रीमाता जगतां पूता पद्मनाभकविस्तुता सर्वेषामपि सर्वासां भूयोत्रो भाग्यवर्षिणी। ॐ शान्ति शान्ति शान्तिः। श्रीमात्रे नमः। श्रीमत्कामेश्वरप्रेमभूषणं शुभपोषणं श्रीमत्रीं भाग्यसौभाग्यधात्रीं कामेश्वरीं भजे। हरित्रा कुंकुम श्रीमद्वस्त्रालंकारशोभितां जननीं जगतां देवीं शुभकामेश्वरीं भजे। उद्यद्भामतमाशोभां अरुणाम्बरभासुरां रत्नसिंहासनासेनां भाग्यकामेश्वरीं भजे। पाशांकुशधरां इक्षुषरासशरधारिणीं दौर्भाग्यनाशिनीं सौभाग्यकामेश्वरीं भजे। जगत्कुटुंबिनीं धन्यां कारुण्यान्याम् अमृतवर्षिणीं दरास्ते रासनां वित्यं दिव्यकामेश्वरीं भजे। श्रीमाता जगतां पूता पद्मनाभकविस्तुता सर्वेषामपि सर्वासां भूयोत्रो भाग्यवर्षिणी। ॐ शान्ति शान्ति शान्तिः।